नमो नमः। पत्रद्वारा संस्कृतं चतुर्थी परीक्षा कोविदः पाठ्यपुस्तकं द्वितीयः पाठः। तृतीयः विभागः 36तमं पृष्ठं सुभाषितानि। प्रथमं सुभाषितम्। यदचेतनोऽपि पादैः स्पृष्टः प्रज्वलति सवितुरिनकान्तः तत्तेजस्वी पुरुषः परकृतनिकृतिं कथं सहते। अत्र पदविभागः। यत् अचेतनः अपि इति संधिविग्रहः कृतः। पादैः स्पृष्टः प्रज्वलति इति भिन्न भिन्न शब्दाः। सवितुः अधिकम् इनकान्तः। सवितुः इनकान्तः। अत्र संधिविग्रहः। विसर्गस्य रकारः अभवत्। सवितुः इनकान्तः। तत् तेजस्वी पुरुषः इति भिन्न भिन्न शब्दाः। परकृत निकृतिं कथं सहते। एते सर्वे भिन्न भिन्न स्वतंत्र शब्दाः। इदानीम् अन्वयः। इनकान्तः अचेतनः अपि सवितुः पादैः स्पृष्टः यत् प्रज्वलति तत् तेजस्वी पुरुषः परकृतनिकृतिं कथं सहते इति अन्वयः 37तमे पृष्ठे लिखितः अस्ति। पुनः अनन्तरं पश्यामः। प्रथमम् अन्वयार्थं पठामः। अन्वयार्थः। इनकान्तः। इनकान्तः इति सूर्यकान्तमणिः। एकं रत्नम् अस्ति, तस्य नाम सूर्यकान्त। इनकान्त इति नाम अस्ति। अचेतनः अपि। अचेतनः इत्युक्ते किं? चेतनारहित वस्तु। चेतना नास्ति, सजीवः नास्ति, जीवरहितः, चेतनारहितः चेत् अपि सवितुः। सवितृ इति ऋकारान्त शब्दः अस्ति। सूर्यस्य इति अर्थः। पादैः इत्युक्ते किरणैः। सूर्यस्य पादः इत्युक्ते सूर्यस्य किरणः। स्पृष्टः। स्पृष्टः इत्युक्ते किं? स्पर्शः अभवत्। यदा स्पृष्टः भवति तदा इति अर्थः। यत् यथा। इदानीं यत् तत् इति वाक्यद्वयं यत् तत् इति शब्दैः योजितम् अस्ति। यत् तत्। किन्तु अत्र अर्थः यथा तथा। प्रज्वलति इत्युक्ते किं? सम्यक् ज्वलति। तत् तथा। तेजस्वी। तेजस्वी इत्युक्ते अभिमानी। अभिमानी इति शब्दः। पश्यतु। अभिमानः अस्ति अस्य इति। अभिमानी तद्धितान्त शब्दः। परकृत निकृतिं। पर इत्युक्ते अन्यः। कृतम् अन्यैः कृतं। निकृतिं। निकृति इत्युक्ते अपमानः। अन्यैः कृतम् अपमानं कथं सहते। कथं सहते इति प्रश्नः अस्ति। उत्तरं किं? न सहते इति उत्तरम्। प्रश्नः अस्ति कथं सहते, कथं सोढुं शक्नुयात्। उत्तरं किं? न सहते। सोढुं न शक्नुयात्। सोढुं सोढुं सोढुम् इत्युक्ते सः इत्यस्य तुमुन् प्रत्ययान्तम्। सोढुम्।
सः इत्यस्य तुमुन् प्रत्ययान्तः। कथं सहते इति प्रश्नः अस्ति, उत्तरं किं? न सहते इति उत्तरं। तात्पर्यं लोके सामान्यः पुरुषः अपि अन्यैः कृतं स्वस्य अपमानं न सहते। यदि सामान्यः पुरुषः न सहते तर्हि स्वाभिमानी पुरुषः अन्यैः कृतम् अपमानं न सहते इति तु न वक्तव्यम्। इत्युक्ते वक्तुम् आवश्यकता नास्ति। तस्य उदाहरणम् अपि कविना दत्तम्। किम् उदाहरणं? सूर्यकान्तमणिः। यदा सूर्यकान्तमणिः सूर्यकिरणैः स्पर्शं प्राप्नोति, इत्युक्ते किं? सूर्यकिरणाः सूर्यकान्तमणौ पतन्ति। तेन सूर्यकान्तमणिः प्रकाशितः भवति। कथं? प्रज्वलितः भवति। तदा सूर्यकान्तमणिः झटिति प्रज्वलति। पश्यतु, यदि सूर्यकान्तमणिः अचेतनः अस्ति तथापि तस्य एतादृशः स्वभावः अस्ति, तर्हि यदि सजीवः मानवः स्वाभिमानी पुरुषः अस्ति तर्हि पादस्पर्शेन इत्युक्ते किम्? पादस्पर्शेन इत्युक्ते अपमानेन सः क्रुद्धः भविष्यति। यथा सूर्यकान्तमणिः प्रज्वलितः भवति तथा मानवः, स्वाभिमानी मानवः क्रुद्धः भवति। सचेतनानां विषये तु न वक्तव्यम् एव नास्ति, इत्युक्ते आवश्यकता नास्ति। स्वाभिमानी पुरुषः अपमानं न सहते इति तात्पर्यम्। महोदय मराठीत सांगा ना एकदा अर्थ थोडं. हा मॅडम, एक जरा प्रश्न आहे हा की असं जेव्हा सुभाषित विचारतील तर हे असंच लिहायचं का सगळं? हा इदानीं सुभाषितं पदविभाग, अन्वयार्थ आणि तात्पर्य. इदानीं सर्वमपि हे- पृच्छन्ति इति न, कदाचित् पृच्छन्ति पदविभागं तात्पर्यं च लिखत, कदाचित् पृच्छन्ति पदविभागम् अन्वयार्थं च लिखत, कदाचित् लिखन्ति अन्वयं तात्पर्यं च लिखत। किं पृच्छन्ति तावदेव लेखनीयम्। आमाम् महोदय, शब्दः पारकृत निकृतिं शब्दः कीदृशः शब्दः अस्ति? समासः अस्ति? सामासिकशब्दः अस्ति। समासः अस्ति। योग्यम्। यदा शब्दः लैक् देट् विग्रह कर्तुं न शक्नुमः, अत्र न कर्तुं शक्नुमः। अस्तु, यदि विग्रहं कर्तुं न शक्नोति तर्हि तथा भवतु। केवलम् अत्र वयं कः अर्थः इति पश्यामः। ओके, धन्यवादः महोदय। अनन्तरम् अत्र अन्वयः अस्ति। अन्वयः कथं करणीयः? प्रथमं क्रियापदं किम् अस्ति इति पश्यामः। अत्र प्रथमवाक्ये प्रज्वलति इति क्रियापदम् अस्ति। प्रज्वलति इति क्रियायाः कः कर्ता अस्ति? इनकान्तः। इनकान्तः प्रज्वलति। अतः वयं गद्यवाक्ये प्रथमं कर्तृपदम्, अन्तिमं क्रियापदम्, मध्ये अन्ये सर्वे शब्दाः, एवं वाक्यं लिखामः। अतः अत्र वाक्यस्य प्रारम्भे इनकान्तः इति कर्तृपदम्, वाक्यस्य अन्ते प्रज्वलति इति क्रियापदम्, मध्ये अन्ये सर्वे शब्दाः। इदानीम् इनकान्तः इति प्रथमम्। कीदृशः इनकान्तः? अचेतनः इनकान्तः। अतः अचेतनः इनकान्तः। इनकान्तः अचेतनः अपि
अनन्तरं पुनः कीदृशः इनकान्तः स्पृष्टः इनकान्तः यस्य स्पर्शः अभवत् एतादृशः इनकान्तः केन स्पर्शः सवितुः पादैः अतः सवितुः पादैः स्पृष्टः इति वाक्यस्य अर्धभागः प्राप्तः मध्ये लिखितः। इदानीं वाक्यद्वयं योजनीयं के शब्दाः यत् तत् इति शब्दाः। इदानीं यत् इति शब्दः प्रथमवाक्यस्य आरम्भे यदि वयं लिखामः तथापि योग्यम्। यत् इनकान्तः अचेतनः अपि सवितुः पादैः स्पृष्टः प्रज्वलति प्रथमं वाक्यं समाप्तं। मध्ये तत् द्वितीयवाक्यं योजयितुं तत् इति पदं मध्ये आगच्छति, मध्ये लिखामः। इदानीं द्वितीयं वाक्यं। द्वितीयवाक्यस्य क्रियापदं किं? सहते इति क्रियापदं। तद् वाक्यस्य अन्तिमस्थाने क्रियापदं भवति। कः सहते? पुरुषः, कर्तृपदम्। अतः आरम्भे द्वितीयवाक्यस्य आरम्भे पुरुषः, द्वितीयवाक्यस्य अन्ते सहते इति क्रियापदम्। इदानीं पुरुषः इति कर्तृपदम्। कीदृशः पुरुषः? तेजस्वी पुरुषः। अतः तेजस्वी पुरुषः द्वितीयवाक्यस्य आरम्भे द्वितीयवाक्यस्य अन्ते सहते इति क्रियापदम्। इदानीं क्रियापदेन सह प्रश्नः अस्ति खलु? प्रश्नं प्रष्टुं कथम् इति प्रश्नार्थक अव्ययम् अस्ति खलु? अतः कथं सहते इति एकत्र लिखामः। कथं सहते। अतः तेजस्वी पुरुषः इति आरम्भे कर्तृपदम्, कथं सहते इति प्रश्नः क्रियापदम्, अन्ते लिखामः। मध्ये एकः एव शब्दः अवशिष्टः अस्ति, परकृत निकृतिम्। एतं शब्दं मध्ये लिखामः। एवं द्वितीयं वाक्यं तेजस्वी पुरुषः परकृत निकृतिं कथं सहते इति द्वितीयं वाक्यम्। वाक्यद्वयं यत् तत् एतेन योजितम्। प्रथमवाक्यस्य आरम्भे यत्, द्वितीयवाक्यस्य आरम्भे तत्। एवं वाक्यद्वयस्य योजना भवति। एवं अन्वयः अस्ति। अत्र कापि समस्या अस्ति चेत् पृच्छन्तु। मॅडम जरा ह्याचा मराठीत थोडा अर्थ सांगा ना. मराठी अर्थः। अत्र अन्वयार्थः इति लिखितः अस्ति खलु? तत्र पश्यतु। इनकान्तः सूर्यकान्त नावाचं रत्न, अचेतनः अपि, अचेतन म्हणजे निर्जीव, अपि म्हणजे सुद्धा, सवितुः सूर्याच्या किंवा सूर्याचे, पाद म्हणजे किरण, पादचा दुसरा अर्थ पाय, पायाचा स्पर्श एखाद्याला करणे म्हणजे काय? त्याचा अपमान करणे, पाद प्रहार, लत्ता प्रहार ना, म्हणून पाद स्पर्श याचा अर्थ इथे अपमान। इतर वेळी इथे सूर्याचे किरण असा शब्द आहे, तर सूर्याचे किरण पडणे म्हणजे ऊन पडणे त्याच्यावर असा अर्थ। स्पृष्टः स्पर्श केलेला। यत आणि तत्, जे आणि ते, म्हणजे इथे अर्थ जसे आणि तसे। म्हणजे एक उदाहरण दिलंय आणि त्याच्यावरनं दुसरं सिद्धांत सांगितलाय। प्रज्वलती खूप पेटून उठतो, प्रज्वलती। तेजस्वी अभिमानी पुरुषः, अभिमानी तेजस्वी माणूस। आता संस्कृत मध्ये जे पुरुष शब्द येतो तो कुठलाही स्त्री पुरुष या अर्थाचा नसतो, माणूस या अर्थाचा असतो। त्यामुळे तो स्त्री पुरुष या अर्थाने आलेला नसतो। परकृत निकृतिं, पर म्हणजे परका दुसरा, कृत म्हणजे केलेला, निकृती म्हणजे अपमान, दुसऱ्याने केलेला अपमान। कथम कसा बरं?
सहते सहन करेल. कसा बरं सहन करेल? या प्रश्नातून कवीला काय उत्तर अपेक्षित आहे? नाही सहन करणार. इति तस्य उत्तरम अपेक्षितम. हे कवीला हवं असलेलंच उत्तर द्यायचंय त्या प्रश्नातनं. याला प्रश्नालंकार असं म्हणतात. यद अपेक्षितम उत्तरम तद एव तत्र भवति, अन्यद उत्तरम न भवति. एषः प्रश्नालंकारः. आता असा कवी संकेत आहे की सूर्यकांत मणी जो आहे तो उन्हात ठेवला की तो पेटून उठतो, असं कवी संकेत आहे. तसं चंद्रकांत नावाचं रत्न आहे, ते चांदण्यात ठेवलं, त्याच्यावर चंद्राचं चांदणं पडलं की ते वितळतं, विरघळायला लागतं. द्रवणे म्हणतो ना आपण, पाझरतो पाझरतो. चंद्रकांत चंद्रकांत. तसं हे सूर्यकांत आहे की ते उन्हात ठेवलं की ते पेटून उठतं. महोदय, हा, सुभाषितानि यदा वयम् अर्थः कुर्मः, तेजस्वी शब्दस्य बहवः अर्थाः कर्तुं शक्नुमः. किं वयं कोऽपि सम्यक् और सूटेबल अर्थं कर्तुं शक्नुमः? अथवा पुस्तके यत् अस्ति तत् एव स्मरणीयम्? न, एवं नास्ति. योग्यम् अर्थं किमपि वयं चित्वा लिखामः योग्यम् अस्ति चेत्. धन्यवादः. महोदय, अचेतन इति विशेषणम् अस्ति इनकान्तस्य. अचेतन इति प्रथमं योजयितुं शक्नुमः. आम्. अचेतनः इनकान्तः. अचेतनः अपि इनकान्तः. यात् अचेतनः अपि इनकान्तः सवितुः पादैः स्पृष्टः प्रज्वलति, तत् तेजस्वी पुरुषः परकृतनिकृतिं कथं सहते? आम्. योग्यम्. महोदय, याचा अर्थ असाच झाला ना मग की साधारण लोक अपमान सहन करू शकत नाही, तर स्वाभिमानी मनुष्य अपमान सहन करू शकतील असं कसं म्हणू शकतो आपण? असंच ना? आम्, योग्य. अधुना द्वितीयं सुभाषितम्. अकृत्यं नैव कर्तव्यं प्राणत्यागेऽपि संस्थिते, न च कृत्यं परित्याज्यम् एष धर्मः सनातनः. पदविभागः. अकृत्यं न एव कर्तव्यं. नैव इत्यस्य सन्धिविग्रहः न एव. प्राणत्यागे अपि, अत्रापि सन्धिविग्रहः प्राणत्यागे अधिक अपि संस्थिते. इदानीं द्वितीयचरणे न च कृत्यं परित्याज्यम् एषः धर्मः. एषः इति सन्धिविग्रहः. एषः धर्मः सनातनः. इदानीम् अन्वयः. प्राणत्यागे संस्थिते अपि अकृत्यं न कर्तव्यम् एव, कृत्यं च न परित्याज्यम् एषः सनातनः धर्मः. इदानीम् अन्वयार्थः. प्राणत्यागे इत्युक्ते किं? प्राणनाशे. संस्थिते अपि, आगते अपि. अकृत्यं दुष्टकार्यं, दुष्कृत्यं. न कर्तव्यम् एव, न करणीयम् एव च, तथा च कृत्यं तत्कार्यं न परित्याज्यं, न त्यक्तव्यम्. एषः सनातनः इत्युक्ते चिरन्तनः धर्मः. तात्पर्यं. सामान्यतः लोके जनाः आपत्काले यत् किमपि अकार्यं कर्तुं सिद्धाः भवन्ति. तथा च लोके आभाणकः अस्ति. युद्धात् आणि प्रेमात् सर्व काही क्षम्य असतं. किमर्थं? न योग्यम्. आपत्काले अपि अकार्यं न करणीयम् इति अत्र लिखितम् अस्ति. किन्तु अस्माकं संस्कृतिः अस्मान् उपदिशति यत् यस्यां कस्याञ्चित् अपि परिस्थितौ मनुष्येण
अकार्यं न करणीयम् प्राणत्याग प्रसंगे अपि प्राप्ते अकार्यस्य चिन्तनं न युक्तम् यथा अकार्यस्य करणं न युक्तम् इति एकः नियमः तथा द्वितीयः नियमः स्वस्य धर्मस्य सत्कार्यस्य परित्यागः अपि न युक्तः सत्कार्यं नैव परित्यक्तव्यम् इति अस्माकं धर्मः इति द्वितीयः नियमः एषः धर्मः सनातनः एषः चिरन्तनः धर्मः इत्यस्य कः अर्थः अस्माकं धर्मे एतद् लिखितम् अस्ति धर्मशास्त्रे एतद् लिखितम् अस्ति इति एकः अर्थः द्वितीयः अर्थः कः एतद् अस्माकं कर्तव्यं धर्मः इत्युक्ते कर्तव्यम् इति द्वितीयः अर्थः एवं धर्मः इति शब्दस्य अर्थद्वयम् एकं नियमः धर्मशास्त्रम् अथवा कर्तव्यम् इति अर्थः अधुना अन्वयं पश्यामः अत्र वाक्यद्वयम् अस्ति क्रियापदं नास्ति किन्तु क्रियां दर्शयितुं प्रथमवाक्ये कर्मणि विध्यर्थक धातु साधित विशेषणं कृत्य प्रत्ययान्तं योजितम् अस्ति किम् अस्ति तत् कर्तव्यम् इति कृत्य प्रत्ययान्तं योजितम् अस्ति तव्यत् प्रत्ययान्तं योजितम् अस्ति अतः तत् क्रियायाः क्रियापदस्य स्थानं स्वीकरोति अतः तद् अन्ते नकारः अस्ति चेत् क्रियया सह भवति संस्कृते नकारः क्रियया सह भवति रामः वनं न गच्छति रामः अयोध्यां न गच्छति अत्र न गच्छति न इत्यस्य योजना कुत्र क्रियापदेन सह क्रियया सह अतः न कर्तव्यं तत्र न इत्यस्य स्थानं कर्तव्यम् इति शब्दस्य समीपे पूर्वं न कर्तव्यम् इति इदानीम् एतद् अन्तिमस्थाने क्रियायाः स्थाने किं न कर्तव्यम् इदानीम् अकृत्यं न कर्तव्यम् अकृत्यम् इति पदम् कदा न करणीयं प्राणत्यागे संस्थिते अपि अतः प्राणत्यागे संस्थिते अपि अकृत्यं न कर्तव्यम् इति अत्र लिखितमस्ति अथवा अकृत्यं प्राणत्यागे संस्थिते अपि न कर्तव्यम् इति प्रथमवाक्यस्य अन्वयः न कर्तव्यम् एव इति प्रथमं वाक्यं द्वितीयं वाक्यम् अत्र पुनः क्रियापदं नास्ति किमस्ति कृत्य प्रत्ययान्तं कर्मणि विध्यर्थक धातु साधित विशेषणं परित्याज्यम् इति अस्ति तद् अन्ते लेखनीयं क्रियां दर्शयति अतः तत्रापि न अस्ति अतः न परित्याज्यम् इति लेखनीयं किं न परित्याज्यं कृत्यम् अतः तत् अग्रे आरम्भे कृत्यं च न परित्याज्यम् इति द्वितीयं वाक्यम् इदानीं तृतीयं वाक्यं किम् एषः सनातनः धर्मः अत्र क्रियापदं किम् अस्ति इति क्रियापदम् एषः सनातनः धर्मः अस्ति क्रियापदं सुभाषिते लिखितं नास्ति वयं यदि लिखामः क्रियापदं तत् वयं कंसे लिखामः यदि क्रियापदं लेखनीयं नो चेत् न लिखन्तु एषः सनातनः धर्मः इति पर्याप्तम् एवम् अस्य सुभाषितस्य अन्वयः अत्र कापि समस्या अस्ति चेत् पृच्छन्तु महोदय हा संस्थिते किं वयं तस्य विवरणं त्याग कर्तुम् अवस्था प्राप्ते अपि कर्तुं शक्नुमः हा प्राणत्यागस्य परिस्थितिः अस्ति प्राणत्यागस्य प्रसङ्गः अस्ति तथा तदापि ओके महोदय हा
अस्ति अत्र न दत्तं हा, परन्तु अद्याहार इति लिखितुं वयं शक्नुमः। हा हा अस्ति इत्यस्य हा? अध्याहारः योग्यम् अद्याहार हा, अस्ति न? अध्याहारः योग्यम् हम्म. अपि एक अस्ति अत्र कोऽपि कर्ता नास्ति क्रियापद नास्ति एतत् वदा कथं केवलं कर्म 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 किमर्थम् अत्र कर्तृपदं नास्ति यतः अत्र कर्मणि प्रयोगः अस्ति अतः कर्तृपदस्य आवश्यकता नास्ति अत्र कर्मपदस्य आवश्यकता अस्ति तद् लिखितमस्ति अकृत्यम् इति कर्मपदम् अस्ति कर्तव्यम् इति विशेषणम् अस्ति कृदन्तम् अस्ति हा तत् क्रियायाः स्थानं स्वीकरोतु किं न कर्तव्यम् अकृत्यं न कर्तव्यम् इति केन न कर्तव्यं रामेण लक्ष्मणेन सीतया जनैः मया त्वया किमपि भवितुमर्हति कर्तृपदं तद् न आवश्यकम् हा अतः नास्ति आवश्यकं नास्ति महोदय दुसऱ्या वाक्याचा धन्यवाद. मराठीत अर्थ सांगा ना. हा इदानीम् अकृत्यं वाईट कृत्य हा यथा अत्र अन्वयार्थः अस्ति प्राणत्यागे प्राणत्यागाची वेळ आली संस्थिते अपि वेळ आली असता अवस्था आली असता वेळ आली असता अकृत्यं वाईट कृत्य न कर्तव्यम एव करूच नये तथा तसेच कृत्यम चांगले काम न परित्याज्यम सोडू नये हा एषः सनातन धर्म आहे हे आपलं कायमचं कर्तव्य आहे कायमचा हा शब्द सगळ्या पिढ्यांना सगळ्या देशांना सगळ्या काळांना सगळीकडे लागू होतो सनातन हा